आदित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिसुधा गात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपी जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्रणवश्च महाद्युतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्न